गणेभ्यो गणपति विष्णवो नमो नमो व्रातेभ्यो व्रातपति विष्णवो नमो नमो गृत्सेभ्यो गृत्सपति विष्णवो नमो नमो विरूपेभ्यो विश्वरूपे विष्णवो नमो नमः सेनाभ्यः सेनानि विष्णवो नमो नमो रथभ्यो अरथे विष्णवो नमो नमः क्षत्रिभ्यः संगृहेत्रि विष्णवो नमो नमो महद्भ्यो अर्भके विष्णवो नमः नमस्तक्षभ्यो रथकारे विष्णवो नमो नमः कुलालेभ्यः कर्मारे विष्णवो नमो नमो निखादेभ्यः पुञ्जिष्ठे विष्णवो नमो नमः स्वनिभ्यो मृगयो विष्णवो नमो नमः स्वभ्यः स्वपति विष्णवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च विक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुष्टमाय च कुमते च नमो हृष्वाय च वामनाय च नमो भ्रियते च वरिखीयसे च नमो वृद्धाय च संवृधे च नमो ग्र्याय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्राय